इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका ऋचा झा। अथ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य तेलंगानाराज्यस्य आदिलाबादस्थले 55,000,000,000 व्ययेन समारप्स्यमाणानाम् अनेकासां विकासात्मकपरियोजनानाम् उद्घाटनं जनार्पणम् आधारशिलां च स्थापितवान्। रक्षामन्त्रिणा राजनाथसिंहेन उक्तं यत् भारतम् आत्मनिर्भरतां विना राष्ट्रियहितानुरूपं वैश्विकप्रकरणेषु स्वतन्त्रतया निर्णयं ग्रहीतुं न शक्नोति। सर्वोच्चन्यायालयेन प्रख्यापितं यत् सदने भाषणमतदानाभ्यां सांसदैः विधायकैश्च उत्कोचस्वीकरणे सम्प्रति विधिकार्याचरणात् विमुक्तिः नैव भविष्यति। अपि च क्रिकेट् वार्तायां विमेन्स् प्रीमियर लीग क्रिकेट् प्रतिस्पर्धायाम् अद्य बेंगलुरुनगरे यूपी वॉरियर्स इत्येतत् दलं रॉयल चैलेंजर्स इत्येतत् दलं सम्मुखीकरिष्यति। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य तेलंगानाराज्यस्य आदिलाबादस्थले 55,000,000,000 व्ययेन समारप्स्यमाणानाम् अनेकासां विकासात्मकपरियोजनानाम् उद्घाटनं जनार्पणम् आधारशिलां च स्थापितवान्। एताः परियोजनाः विद्युत् रेलमार्ग इत्यादिभिः सम्बद्धाः सन्ति। अवधेयं वर्तते यत् प्रधानमन्त्री अद्य द्विदिवसीयायां तेलंगानायाः यात्रायाम् अस्ति। तेलंगानाराज्यस्य यात्रायाः प्रथमे चरणे श्रीमोदिना पेद्दापल्ली नगरे राष्ट्रियतापविद्युत् निगम लिमिटेड् इत्यभिनामधेयकस्याः तेलंगाना महाताप विद्युत् केन्द्र परियोजनायाः 800 मेगावाट् मितस्य द्वितीयः घटकः राष्ट्राय समर्पितः। अल्ट्रा सुपर क्रिटिकल प्रौद्योगिकी आधारिता एता परियोजना अस्मै राज्याय 85% यावत् विद्युदापूर्तिं करिष्यति। अनया परियोजनया अशेषे हि देशे राष्ट्रियताप विद्युत् निगम लिमिटेड् NTPC इत्यस्य सर्वेषु विद्युदापूर्ति केन्द्रेषु भूयोऽपि 42% यावत् उच्चस्तरीय विद्युदुत्पादनक्षमता संवर्धिष्यति। अत्रावसरे प्रवदन् प्रधानमन्त्री भणितवान् यत् अग्रिमेषु दिवसेषु विकासः इतोऽपि गतिं प्राप्स्यति। श्रीमोदिना अग्रे समुदीरितं यत् विभिन्नराज्यैः 55,000,000,000 30 विकासात्मकपरियोजनाः उद्घाटयन् प्रगति ऐतिह्य नवीनाध्यायो विरचितः। तेनोक्तं यत् एताः परियोजनाः समग्रक्षेत्रे विकासम् अग्रे नेष्यन्ति। एतदतिरिच्य श्रीमोदी सिंगरौली महाताप विद्युत् परियोजनायाः उत्तरप्रदेशे तृतीयचरणस्य 800 मेगावाट् परिमितस्य 2 घटकौ, आन्ध्रप्रदेशस्य विशाखापत्तनम स्थले सिंहाद्री सागरीय जलाधारित हरित हाइड्रोजन संयन्त्रस्य, छत्तीसगढ़स्य च कोरबा स्थले भस्मोड्डयनाधारितस्य FALG इत्यस्य संयंत्र समूहस्यापि आधारशिलां संस्थापितवान्। एतदनन्तरं प्रधानमन्त्री तमिलनाडोः कल्लपक्कम स्थले भाविनी स्थलस्य यात्रां विधास्यति। सायम् असौ हैदराबादनगरं प्राप्स्यति। प्रधानमन्त्री श्वः नागरविमानन अनुसन्धान संघटन केन्द्रं राष्ट्राय समर्पयिष्यति। रक्षामन्त्रिणा राजनाथसिंहेन उक्तं यत् भारतम् आत्मनिर्भरतां विना राष्ट्रियहितानुरूपं वैश्विकप्रकरणेषु स्वतन्त्रतया निर्णयं ग्रहीतुं न शक्नोति। अद्य राष्ट्रियराजधान्याम् अस्य वर्षस्य डेफकनेक्ट् इत्येतस्य उद्घाटनं कुर्वता मन्त्रिणा उक्तं यत् भारतं विकसितराष्ट्रं निर्मातुं प्रौद्योगिकी सम्बद्धा वृद्धिः आवश्यकी भूयात्। तेनोक्तं यत् नरेन्द्र मोदी प्रशासनं रक्षोत्पादनक्षेत्रम् आत्मनिर्भरं निर्मातुं प्रत्येकं पदक्षेपम् उत्थापयति। मन्त्रिणा महत्वपूर्ण रणनीतिक रक्षा प्रौद्योगिकीषु नवाचारान् संवर्धयितुं IDEX अदिति इति योजना समारब्धा। तेनोक्तं यत् इयं योजना युवकेभ्यः नवाचारान् संवर्धयिष्यति तथा देशं प्रौद्योगिकी क्षेत्रे संवर्धनाय सहायतां करिष्यति।
तेन उल्लिखितं यत् प्रशासनं निरन्तरं सकारात्मक स्वदेशीकरणसूचीं प्रख्यापयिष्यति, यस्यां सूच्यां केचन अवसराः उपकरणानि च सम्मिलितानि सन्ति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। सर्वोच्च न्यायालयेन प्रख्यापितं यत् सदने भाषणमतदानाभ्यां सांसदैः विधायकैश्च उत्कोच स्वीकरणे सम्प्रति विधिकार्याचरणात् विमुक्तिः नैव भविष्यति। मुख्य न्यायाधीशस्य DY चन्द्रचूडस्य अध्यक्षतायुतानां 7 न्यायाधीशानां संविधानपीठेन सर्वसम्मत्या झारखण्ड मुक्तिमोर्चा उत्कोच प्रकरणे 5 न्यायाधीशानां पीठेन एकेन 98-990तमे वर्षे प्रदत्तः निर्णयः निरस्तीकृतः। अवधेयं वर्तते यत् झारखण्ड मुक्तिमोर्चा उत्कोच प्रकरणे न्यायालयेन सांसदैः विधायकैश्च विधानमण्डले भाषणाय मतदानाय च उत्कोच स्वीकरणे विधिकार्याचरणात् मुक्तेः निर्णयः श्रावितः आसीत्। शीर्षन्यायालयेन निगदितं यत् उत्कोचग्रहणं संसदीय विशेषाधिकारैः संरक्षितं नास्ति। सर्वोच्चन्यायालयस्य अस्य निर्णयस्य प्रधानमन्त्रिणा स्वागतं कृतम्। प्रोक्तं च यत् शीर्षन्यायालयस्य अनेन निर्णयेन निर्मलराजनीतिः अथ च जनानां प्रशासने विश्वासः वर्धिष्यति। विदेशमन्त्रिणा डॉक्टर एस जयशंकरेण मॉरिशस देशे महाशिवरात्रि समारोहावधौ सञ्जातायां दुर्भाग्यपूर्ण दुर्घटनायां दुःखं प्रकटितम्। डॉक्टर जयशंकरः अस्मिन् काठिन्ये समये शोकसन्तप्तान् परिवारान्, मॉरिशस देशस्य जनान् च प्रति स्वीयसंवेदनां व्यक्तीकृतवान्। ह्यः उत्सवस्य अनुष्ठानस्य अवधौ विद्युत् सम्पर्कदोषात् एकस्मिन् याने अग्निः प्रज्वलितः, येन 6 तीर्थयात्रिणः मृत्युमुपगताः। केन्द्रीय आयस मन्त्री ज्योतिरादित्य सिन्धिया अद्य हिसार जनपदे जिन्दल स्टेनलेस लिमिटेड इत्यस्य भारतस्य प्रथमस्य हरित हाइड्रोजन संयन्त्रस्य आभासीय माध्यमेन उद्घाटनं कृतवान्। अनया परियोजनया प्रतिवर्षं प्रायशः 700-200 मीट्रिक टन मितस्य कार्बनोत्सर्जनं भविष्यति। केन्द्रीय स्वास्थ्य परिवार कल्याण मंत्री डॉक्टर मनसुख मांडवीयाः अद्य नवदिल्ल्याम् अखिल भारतीय आयुर्विज्ञान संस्थाने एकीकृत स्वास्थ्यानुसन्धानाय आयुष ICMR इत्येतस्य आगामी केन्द्रस्य शुभारम्भं विहितवान्। अस्य केन्द्रस्य लक्ष्यं पारम्परिक भारतीय ज्ञान आधुनिक चिकित्सयोः एकेन सह उपयोगं कृत्वा रोगेभ्यः सकल स्वास्थ्योपचार प्रदानं वर्तते। एतानि केन्द्राणि दिल्ली, जोधपुर, ऋषिकेश प्रदेशानाम् अखिल भारतीय आयुर्विज्ञान संस्थानेषु संस्थापयिष्यन्ते। भारत ऋतु विभागेन श्वः आरभ्य गुरुवासरं यावत् पश्चिम हिमालयीय क्षेत्रेषु वृष्टिः, तुषारवृष्टिश्च अनुमानितः। तत्रैव जम्मू कश्मीर, लद्दाख, गिलगित, मुजफ्फराबाद, हिमाचल प्रदेश, उत्तराखण्ड राज्येषु अल्प मध्यमस्तरीय वृष्टिः भविष्यति। विभागेन संसूचितं यत् पश्चिमीय विक्षोभकारणात् पश्चिम हिमालयीय क्षेत्रः प्रभावितः भविष्यन्ति। विमेन्स प्रीमियर लीग क्रिकेट प्रतिस्पर्धायाम् अद्य यूपी वॉरियर्स इत्येतत् दलं रॉयल चैलेंजर्स इत्येतत् दलं सम्मुखीकरिष्यति। इयं स्पर्धा बेंगलुरु नगरस्य चिन्नास्वामी क्रीडाङ्गणे अद्य सायं 7:30 आरप्स्यते। ह्यः रात्रौ बेंगलुरु नगरस्य चिन्नास्वामी क्रीडाङ्गणे दिल्ली कैपिटल्स दलेन गुजरात जॉयंट्स दलं 25 धावनाङ्कैः पराजितम्। इति वार्ताः।